पिता प्रार्पय दुःश्रेष्ठतमाय कर्मणे हरिः ओम् अग्नादागि विपदे गृणानो हव्यदादते निहोता सत्सि परिहि हरिः ओम् आपो भवन्त भीतरे संयोरभिस्रवन्तुनः हरिः ओम् हरिः ओम् भूमिचक्रे व्याहरेत् नमैति पश्चात् नारायणादेत्युपरिष्ठात् भूमित्येकाक्षरम् नमैति द्वे अक्षरे नारायणादेत पञ्च अक्षराणि एतद्वै नारायणस्याष्टाक्षरम् परम् योगवै नारायणस्याष्टाक्षरम् वरमध्येति अरपपर सर्वमायुदेति इन्दते प्रजापत्यम् राजस्पोषम् गौपत्यम् ततोऽमृतत्वमस्तुते ततोऽमृतत्वमस्तुतदिति यदेवम् वेद इत्युपनिषति रकर्माण्याचाराद्यान गृह्यन्ते उदकेन पूर्वपक्षाः पुण्याकेषु कार्याणि यज्ञोपवीतना अप्रदक्षिणम् चामोगि महाभागम् रघुवीरम् महाबलम् विजयेन महतारां तं रामम् छत्रावृतारणम् सन्दृष्ट्वा शत्रुहन्तारम् महर्षीणाम् सुखावहम् बभूवृता वैदेशी भर्तारम् परिषस्वते सर्वलोकशरण्याद राघवाजमहात्मने निवेदतु माम् क्षिप्रम् विभीषणमुपस्थितम् तासामाविरभोचौरिस्वजमानमुकाम् पुजाः पीताम्बरदरस्वग्भिः साक्षान् मन्मथमन्मदः वैकुण्ठे तु भरे लोके श्रियासाब्दम् जगत्परीः आस्ते विष्णुनिचम् चात्मा भक्तैर्भागवतैः सह ज्योतिम् स विष्टर्भुवनानि विष्टर्भनानि विष्टर्गिरजातिसस्य नद्यः समुद्रास्य सदेव सर्वम् यदस्ति यन्नास्ति विप्रवर्य माध्यापि परमानन्दम् त्यक्त्वा वैकुण्ठमुत्तमम् स्वामि पुष्करणी तीरेण भजा सह मोदते वेङ्कटाद्रिसमम् स्थानम् ब्रह्माण्ड नास्ति किञ्चन वेङ्कटेश समो देव न भूत न भविष्यति नमस्तस्मै वराहाय लीलयोद्धरते महीम् पुरमध्यगतोजस्य मेरुकणकणादते फाल्गुणे मासि पूर्णादामुत्तरक्षेन्दुवासरे गोविन्दराज भगवान् प्रातुरासीर्महामुने पद्मा पद्मसरोमध्ये प्रसन्नवदने क्षण प्रातुरासीज्जगन्नाथम् पश्यन्ति प्रियदर्शन भोगिराजगिरिम् गत्वा स्वामि पुष्करणी तटे रमते रमदे कान्ते रमणीये स्त्रियः पतिः சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீல்கடலுள் என்னும் புனையாம் மணிவிளக்காம் பூம்பட்டாம் புல்குமணையாம் திருமார்கரவு சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீல்கடலுள் என்னும் புனையாம் மணிவிளக்காம் பூம்பட்டாம் புல்குமணையாம் திருமார்கரவு त्रिविक्रमस्वचरणामृतमदीयमोद्धानमलङ्करिष्यति ॐ अखिलभुवनजमस्तेमबङ्गाधिलीले विनत विविधभूतव्रातरक्षैकदीक्षे श्रुतिसरसि विदीर्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् श्रीमुषी भक्तिरूपा परित्राणाय च साधूनां विनाशाय च चतुष्कृताम् धर्मसंस्थापनार्तार सम्भवामि युगे युगे श्रीमाधवाङ्ग्रिदलतत्वनित्यसेवा प्रेमाविलासधमनाङ्गुसपादभक्तम् कामादिरोदकरमात्मपदास्थितानाम् रामानुजम् यतिपतिम् नमामि मूर्धना शरणमुपगतानाम् मानवानाम् सुराणाम् अभज वरदमीसम् सच्चिदानन्दरूपम् दिनकरशतकोटिप्रख्याकोटिररत्नम् दिदिलरितभताब्जम् भावजे श्रीनिवासम् आदिदेवतकन्नाथ पुराण पुरुषोत्तम अनन्तदेवदेवेश नमस्ते गरुडध्वज श्रीनगर्याम् महापुर्याम् ताम्रवर्णोत्तरे तटे तिन्त्रिणीमूलधाम्ने श्रीसदगोपाजमङ्गलम् विश्वादादितवेङ्कटेशवरद श्रीमन्तजावारिधे स्वामिन्नद्भुतचर्यभागवमिदम् पञ्चाङ्गमाकन्यताम् सौमुख्याद्भवदीयसन्निधिभवम् यः शृण्वताम् देहिनाम् आरोग्यादिभोगसम्पदे कुर्वन्ति सर्वे ग्रहाः अद्योदयशृणतमार्ताण्डमण्डलोदरादि स्वस्ति स्त्री चान्द्रमानेन श्रीहेवलम्बिनाम संवत्सरः दक्षिणाजनम् शरदृतुः आश्वीतमासः आङ्ग्लसंवत्सरम् 2017 నేడు అక్టోబర్ నెల 8వ తేదీ పరట్టాసి నెల 22వ తేదీ ఆదివారము
Tadia, Mupai Mudo, Badihedu, Apadharani, Natchatra, Mupai Rendo, Nalavai Rendo, Vajram Namajagamo, Nalavai Rendo, Nalavai Edu, Vanati Karadamo, Aido, Mupai Aido, Bhagyam, Wakate, Mupai Tumidi, Repetitum, October and Allah, Tumiravadedi, Ratas and Allah, Yeravai, Mudavadedi, Soma Baramo, Chaviti, Yeravai, Yenemidi Rendo, Kritika, Natchatram, Yeravai Tumidi, Badihedu, Siddhi Namajagamu Pai Aido Mupayadu Baba Karanamu Pujam Nalafai Bhogyam Wakate Yeravai Tumidi Punasravanamu Nedu October Nala Yenevitavatedi Ratas and Allah Yeravai Rendavatedi Adivaramu Tadiya Ababarani Natchatram Vajram Namajagam Vanatikaranam Bhogyam Wakate Mupay Tumidi Kale Vatatatubarjanyaka Prithibi Sasasalini Desoyam Chobarahito Brahmana Samdhane Badaha, Swasti Prajabhya Paribalayantam, Nyarena Margena Mahimage Saha, Gohobra Manebya Sovamastunityam, Loka Samasta, Sukino Bhavantu. Srivari Adastu, Tirumala Devasthanam Jamadita, Yedu Padir.